ओम श्रीगुरुभ्यो नमः हरिः ओम नेत्राय नमः ओम केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः विष्णुवे नमः मध्वाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षराय नमः नारसिंहाय नमः शिवाय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः उपविष्टोर्विजासः ये ते पुंबालकः ये ते समोरदयां ब्रह्मक्रमदमालवेदेतों भोगों वहागुं स्वः ओं महाहावञ्जनः वन्तपः ओं सत्यमूर्च्छवदुरेयं भर्गो देवस्यमहि देवयानः प्रचोदयातो मा पूज्यतिरसमृतं ब्रह्मभोर्भोस्वरं श्रीभगवदाज्ञया भगवत्रे चतुर्दशे सप्तममुहूर्ते श्रीमहाविष्णुराज्ञया प्रवर्तमानस्याद्य ब्रह्मणः तृतीयपरार्धे श्वेतवराहकल्पे वैवस्वतन्वन्तरे कलियुगे प्रथमपादे जगोद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशेऽस्मिन् वर्तमानं व्यावहारिकसाधवानस्य पर्वत्रां संवत्सरे शुभपक्षे शुभतिथौ शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरण एवं विशेषनिर्दिष्टायामस्यां शुभतिथौ यजमानस्य गोत्रस्य नन्दस्य गौतमसुगोत्रस्य गोपालाचरणञ्च सत्यवतीनन्दस्य यामिनन्दस्य धामिनन्दस्य सहकुर्मानं गौतमसुगोत्रस्य मृदामाचरणञ्च लक्ष्मीनक्षमानन्दस्य सहकुर्मानं गौतमसुगोत्रस्य कृष्णमाचरणञ्च सूर्यमानिनन्दस्य ऐश्वर्यानन्दस्य हेमन्तनं सहकुर्मानं ब्रह्मसुगोत्रस्य अमरचेतनन्दस्य कल्याणिनन्दस्य अक्षतलक्ष्मणं ऋतिकानं सहकुर्मानं जनार्दनगोत्रस्य अशोकचरणन्दस्य लक्ष्मीकानं सुन्दरशुभानन्दस्य नवज्योतिनन्दस्य कार्तिकेयानन्दस्य भानुप्रियानन्दस्य स्वातिनन्दस्य सहकुर्मानं उपनीलगोत्रस्य अशोक्यादनन्दस्य रूपणिनन्दस्य कौशिकनन्दस्य तोरल्यादनं सहकुर्मानं कर्णसुगोत्रस्य चंद्रमूर्तिनन्दस्य वैशालिनं सहकुर्मानं पालकुलगोत्रस्य वेङ्कटरमणारेड्डं श्रीदेवीनं साईमनस्वनं साईमनोकरनं सहकुर्मानं श्रीराधागोत्रस्य नारायणनन्दस्य अन्नपूर्णानन्दस्य शशाङ्कसेनन्दस्य कृष्णसायनं सहकुर्मानं पालकुलगोत्रस्य कृष्णारेड्डन्दस्य उमानन्दस्य साईप्रथमरेड्डं सहकुर्मानं इरिगनालगोत्रस्य शरचन्द्ररेड्डन्दस्य सुप्रियानन्दस्य विवेकानन्दस्य भगवान् रेड्डन्दस्य शोभानं सहकुर्मानं वर्धनोलगोत्रस्य हर्षवर्धन रेड्डन्दस्य मनीषनं नरसिंहरेड्डन्दस्य इनुमतिनं सहकुर्मानं शान्तियान्तिगोत्रस्य श्रीशरणन्दस्य विजयलक्ष्मीनन्दस्य श्रीकान्तनन्दस्य अनुशनन्दस्य वर्णिकान् श्रीनाथनन्दस्य श्रवन्तिनन्दस्य सहस्रनन्दस्य सात्विकं सहकुर्मानं कश्यपगोत्रस्य मुखे शेषिनन्दस्य सोनीनन्दस्य विकासनन्दस्य अभिषेकं सहकुर्मानं चिरकुणोलगोत्रस्य वेणु महिपालरेड्डन्दस्य मञ्जुरनन्दस्य यशवन्तरेड्डन्दस्य कवितानं सहकुर्मानं सौरसेनगोत्रस्य मनोचरणन्दस्य सुजातानन्दस्य कृष्णानन्दस्य बालाजी वेङ्कटनं सहकुर्मानं दामोदरगोत्रस्य वेङ्कटरमणानन्दस्य लक्ष्मीनन्दस्य सहकुर्मानं अपोनस्य गोत्रस्य वंशीकृष्णनन्दस्य हिमाचलनन्दस्य सहकुर्मानं वैद्युति महर्षिगोत्रस्य विजयकुमारनन्दस्य कल्याणनन्दस्य विष्णुवर्णिकानन्दस्य जुवानसूर्यानन्दस्य सहकुर्मानं विपरीचट्टगोत्रस्य विकासनन्दस्य पावननन्दस्य लक्ष्मीश्रीनन्दस्य वैभवानन्दस्य सहकुर्मानं अच्युतगोत्रस्य भानुशङ्करनायडु नन्दस्य अनितानायडु नन्दस्य रवि आनन्दनायडु नन्दस्य अनिता नायडु नन्दस्य सहकुर्मानं मेघपालगोत्रस्य मल्लेशनन्दस्य नागवनिनन्दस्य परमेश्वरनन्दस्य साहित्यानन्दस्य माधवनं सहकुर्मानं विपलगोत्रस्य नागवेङ्कटसन्दीपनन्दस्य मौनिकानन्दस्य ज्ञानचैतन्यनन्दस्य वेङ्कटरमणन्दस्य श्यामरणं सहकुर्मानं जनकुलगोत्रस्य नरेशनन्दस्य नागराणिनन्दस्य वनेश्वरं सर्वज्ञानं मन्निकाचं मनमानं सहकुर्मानं विपलगोत्रस्य नागवेङ्कटसन्दीपनन्दस्य मौनिकानन्दस्य ज्ञानचैतन्यनन्दस्य वेङ्कटरमणन्दस्य श्यामरणं सहकुर्मानं जनकुलगोत्रस्य नरेशनन्दस्य नागराणिनन्दस्य वनेश्वरं सर्वज्ञानं मन्निकाचं मनमानं सहकुर्मानं ऐडिपालगोत्रस्य बाबूरावनन्दस्य शिवकुमारनन्दस्य कृष्णकिरणनन्दस्य विनयकार्तिनं दीप्तिमानन्दस्य कियानन्दस्य रोहितानं सहकुर्मानं पश्चिमगोत्रस्य सत्यनारायणनन्दस्य चन्द्रकलानन्दस्य नवीनकुमारनन्दस्य सुनीतानन्दस्य सहस्रानन्दस्य लक्ष्मीनानन्दस्य सहकुर्मानं यारकुलगोत्रस्य मोहन रेड्डिनन्दस्य वाणीनन्दस्य ऋषिकेशरेड्डं सहकुर्मानं चिरकुणोलगोत्रस्य वेणुगोपालरेड्डन्दस्य उमादेवीनन्दस्य हर्षवर्धन रेड्डन्दस्य हरिवर्धन रेड्डं सहकुर्मानं पशुपतिनन्दस्य शिवप्रसन्नन्दस्य स्वातिनन्दस्य सौर्यतेजनन्दस्य सुब्बारावनन्दस्य वेङ्कटरमणं सहकुर्मानं भारतगोत्रस्य वनितानन्दस्य शेषनन्दस्य वेङ्कटश्रीकान्तं सहकुर्मानं कौण्डिन्यगोत्रस्य नरेन्द्रगौडनन्दस्य सन्निधानन्दस्य शेषदेवनन्दस्य मणिकुमारगौडं अवन्तिकानं सहकुर्मानं कौण्डिन्यगोत्रस्य श्रीधरगौडनन्दस्य रतिकानन्दस्य सौम्यं विजयसायगौडं द्राव्यानं सहकुर्मानं कौण्डिन्यगोत्रस्य नागभूषणगौडं स्वरूपनं गायत्रीगौडं निमित्तं सहकुर्मानं गोत्रस्य वेङ्कटरमणं मूर्तिनं धरणानन्दस्य फल्गुनं सहकुर्मानं रामादेवस्य सञ्जीवनन्दस्य श्रावणश्रीयान्दनं सहकुर्मानं भास्करनन्दस्य नागराजनन्दस्य श्रीलतानन्दस्य शिवकुमारं भागवत्यनं सहकुर्मानं ललितानन्दस्य अग्रदेवनन्दस्य अर्जुनन्दस्य सुष्मानन्दस्य निर्भयानं सहकुर्मानं नागेश्वरं प्रभारणमयानं सहकुर्मानं वेदनकुलगोत्रस्य ईश्वररमणं सरस्वतीनन्दस्य योगेशनन्दस्य नन्दितानन्दस्य गुरुचरणन्दस्य नीलानन्दस्य
महेश्वरम अक्षता मारुषम धर्म दुर्गोलवदस्य विश्वनाथ प्रतापयदानस्य सदानंदस्य श्रीयान्य विदीक्षेतनं दैवमानं पद्मनिर्वदस्य अशोकमार शरदानंदस्य हरिशानंदस्य विक्टोरियानंदस्य दियानंदस्य स्निग्धानंदस्य दैवकुटुंबानां पांडवलवदस्य बालकृष्णानंदस्य मंदिरानंदस्य निदानंदस्य मेयस्यानंदस्य देवांशां दैवकुटुंबानां बडगरुचिकस्य सत्यवती देवानंदस्य परिकुमारानंदस्य श्रीगौरनंदस्य निष्कानंदस्य अर्जुननंदस्य पारसरदन रमेशं दिगंनं सहकुटुंबानां श्रीरामनंदस्य सहकुटुंबानां सुगर्णभट्टस्य दयानंद यादवनंदस्य वरलक्ष्मीनंदस्य वाणिज्यनंदनंदस्य नागराज यादवनंदस्य सहकुटुंबानां पुलमालभद्रस्य रोशननंदस्य इंदूरनंदस्य अक्षतानंदस्य निष्ठानंद सहकुटुंबानां कन्नमलभद्रस्य साइकलनंदस्य प्रतिभान षण्मुखनंदनं सहकुटुंबानां भूजलभद्रस्य नरसिंहानंदस्य विजयलक्ष्मण चंद्रशेखरनंदस्य रथानंद सहकुटुंबानां भूजलभद्रस्य कीटश्रीनंदस्य राजनंदस्य चंद्रहासनंदस्य पुनर्नवीनंदस्य सहकुटुंबानां भारद्वाजभद्रस्य रतन बालनंदस्य संजय राणीनंदस्य ऐश्वर्यनंदस्य हर्षितानंदस्य कार्तिकेयराजनंदस्य सहकुटुंबानां जमदग्निभद्रस्य शंकररावनंदस्य शोभा राणीनंदस्य शिवकुमारनंदस्य राधिकानंदस्य गायत्रीनंदस्य महेशनंदस्य श्रीयानंदस्य सहकुटुंबानां कौंडिन्यभद्रस्य जयरामगौडनंदस्य राणीनंदस्य रविकुमारनंदस्य निकितानंदस्य हर्षवर्धनं सहकुटुंब चंद्रपालभद्रस्य हरिप्रसाद रेड्डनंदस्य ज्योतिनंद जितेंद्र प्रसाद वीरेंद्रप्रसाद रेड्डन सहकुटुंबानां लक्ष्मीनंदस्य सहकुटुंबानां परशुरामभद्रस्य जयकुमारनंदस्य लतादेवीनां सार्वजनानां आर्यानां सहकुटुंबानां गौणिनिभद्रस्य वासुगौडनंदस्य काव्यानंदस्य प्रणवीनंदस्य यशस्वीनंदस्य सहकुटुंबानां आरोग्यभद्रस्य हनुमंतनंदस्य लक्ष्मीनंदस्य भारतीनंदस्य स्वातिनंदस्य रुक्मिणीनंदस्य आदित्यानंदस्य सहकुटुंबानां सनातनभद्रस्य रघुसरीनंदस्य लावणीनंदस्य दीपकनंदस्य पवननंदस्य चंद्रशरीनं सहकुटुंबानां सनातनभद्रस्य लोकश्रीनंदस्य रुनंदस्य वेन्दनं जयमानं सहकुटुंबानां पुनर्भद्रस्य कोटेश्वर रावणस्य देशकुमारनंदस्य
वेंकटसायनं वर्षितानं जयकुर्मानं गार्गीवतं संजयनं नवीनं च भास्करनं जयकुर्मानं बालकैवतं सोमयनं ध्रुवादेवीनं निश्च शरण्यानं निश्च लितेशानं निश्च लिनीशानं जयकुर्मानं शिवगोत्रस्य सायकनं श्यामलं जलजनं पद्मानं जयकुर्मानं मधुरबालगोत्रस्य सुधाकरिणं निश्च सर्वजनं निश्च वंशीकृष्णनं निश्च हरिदिव्यानं निश्च स्वरादेवीनां समयुगानं जयकुर्मानं डंगुडुर्गतस्य वरंकुमारेणां निश्च सुष्मानं धनेन मदनमोहनेन मूलक्ष्मीदेवीनां जयकुर्मानं गमनगोत्रस्य दंशकर्मणं राजेश्वरनां निश्च हर्षवर्धनगोत्रं जयकुर्मानं जनार्दनगोत्रस्य सिद्धार्थनां निश्च प्रियदर्शनां निश्च शोभारणां जयकुर्मानं मोहनागोत्रस्य राम भूपालनां श्रावणां च गोवर्धने विजयलक्ष्मणं जयकुर्मानं मार्कण्डेयगोत्रस्य वेणुगोपालनां निश्च वाणेश्वरां च वेदानां च प्रत्युषानां निश्च जयकुर्मानं कमलालगोत्रस्य चतुर्णां निश्च पद्मनां निश्च राजेशकर्मतानां जयकुर्मानं रवालगोत्रस्य रविशंकरनां च दीनां च महामहेश्वरनां विजयलक्ष्मणं जयकुर्मानं वसिष्ठपुत्रस्य विश्वनाथ रवीन्द्रनां निश्च निर्मलानां निश्च अभिजितनां जयकुर्मानं भारतवादिगोत्रस्य मधुनारायणां निश्च निखिलानां निश्च जयकुर्मानं असपतिगोत्रस्य रमादेवीनां निश्च मनोजानां निश्च सूर्यरावणां निश्च जयकुर्मानं कौंडिन्यगोत्रस्य श्रीहरिहर भास्कर पल्लामराजशर्मणां निश्च मीनाक्षी देवीनां निश्च जयेश्वरनां जयकुर्मानं टंगुडोलगोत्रस्य संतोषरेड्डां निश्च उषश्रीणां निश्च अंजनेरेड्डां च प्रचेरेड्डां जयकुर्मानं कौंडिन्यगोत्रस्य वासुदेवनां निश्च सायजनं दीपंखण्ड दक्षिणं सावित्रिनं जयकुर्मानं मुनुगोलगोत्रस्य वीरप्रवीणरेड्डां निश्च चैतन्यनां च अर्ष्णजवानां जयकुर्मानं शिवगोत्रस्य गंजीकुमारं श्रद्धानं चौडीकुमारं कार्तिकेयनं जयकुर्मानं नागेन्द्रमाश्वरस्य रंजितकुमारं निश्च मनीषं रेणुकानं धीर्नं ध्रुवनं गौतमकुमारं जयकुर्मानं गौतमश्वरस्य फणिकुमारं सौजन्यनां च वेंकटनागरदेशं जयकुर्मानं राजेन्द्रं सुरेखानां निश्च शिवरामकृष्णचन्द्रस्य श्रुतेन च बालाजप्रसन्न कलावदनं जयकुर्मानं वीरवेंकटनारायणवर्मणां निश्च वाणीनां निश्च सुरेन्द्रवर्मणां निश्च लक्ष्मीश्रुतीनां यानां ऋषीणां जयकुर्मानं वसिष्ठगोत्रस्य श्रीवत्सलगोत्रस्य जगन्मोहनरावणां निश्च भावनानां जयमानसानां भारतीनां जयकुर्मानं श्रीकल्याणां निश्च सुधानं श्रीवैष्णवं जयकुर्मानं रेणुगोत्रस्य अश्विनरेड्डां निश्च पावनीनां निश्च टीनरेड्डां निश्च रियान्शेड्डां जयकुर्मानं शीतलगोत्रस्य राकेशं सहकुर्मानं कोणालगोत्रस्य दुर्गाप्रसन्न दुर्गाशेषं वेङ्कटजयकुमारं शारक गौरप्रियाणं जयकुर्मानं अग्निमित्राणां निश्च श्रुतीनां निश्च आरुष्णां निश्च ज्ञानेशं रत्नमारणं जयकुर्मानं परिगोत्रस्य अरुणकुमारं निश्च बब्बीदानं गुणाद्यानं गुणवर्धनं जयकुर्मानं परिगोत्रस्य अनिलकुमारं निश्च सत्यसुतं निरीक्षणं समांशिकनं चन्द्रकरानं जयकुर्मानं चिरकुलगोत्रस्य मोहनरेड्डां निश्च वाणीनां निश्च सुजितानां निश्च श्रीरावणीतनां निश्च श्रीलक्ष्मणां निश्च राजारेड्डां जयकुर्मानं कमण्डगोत्रस्य रङ्गैगौडां निश्च मंगम्मनां निश्च सायरं गौडां निश्च तुलसीनां जयकुर्मानं चन्द्रशेखरगोत्रस्य वेङ्कटगोत्रस्य कार्तिकां निश्च मधुरिमानां निश्च महालक्ष्मी सैद्रुतीनां निश्च श्रीनिवासरवणं निश्च सत्यवतीनां निश्च जयकुर्मानं काप्रवेणगोत्रस्य राधेयानां निश्च अंजम्मानां निश्च कृष्णानां निश्च गंगामन्नां च श्रीकान्तां च वरुणीनां च ज्योत्सनां जयकुर्मानं वशिकर्मगोत्रस्य राधाकृष्णानां निश्च ममतानां निश्च दीपकनां निश्च वैशालीनां निश्च वेङ्कटरावणां निश्च लीलानां निश्च जयकुर्मानं पशुपतिगोत्रस्य श्रीकान्तां निश्च ममतानां निश्च श्रेयान्नां निश्च मुकुन्दरां निश्च अनुराधानां निश्च जयकुर्मानं कौंडिन्यगोत्रस्य श्रीनिवासराजनां निश्च श्रीनिवासराजनां निश्च कृष्णकुमारीनां निश्च ऋषिकेशां निश्च श्रीलक्ष्मीनां निश्च नवीनां निश्च अभिज्ञानां निश्च जयकुर्मानं जयशल्यगोत्रस्य चन्द्रशेखरेड्डां निश्च माधुरीणां निश्च साईकृष्णरेड्डां च वज्रमानं जयकुर्मानं पार्वतीगोत्रस्य पुण्डयानां निश्च हेमलतानां च हेमलतानां सिद्धार्थेन्द्राणां निश्च भार्गवीनां निश्च चारुभाषिणां निश्च सूर्यतेजनां जयकुर्मानं कौण्डिन्यगोत्रस्य श्रीधरकोणां निश्च रजितानां निश्च हर्षवर्धनां निश्च परिणयनां जयकुर्मानं निरीशतगोत्रस्य प्रभाकरेड्डां निश्च वाणीश्रीनां निश्च नाग ईश्वररेड्डां जयकुर्मानं कौंडिन्यगोत्रस्य नरसिंहानां सुमित्र लक्ष्मीपतिनां च गीतानां च वेदानां आरोग्यानां जयकुर्मानं
पुलिगोलगोत्रस्य दत्त वेङ्कटेश्वरनाम्यस्य वेङ्कटरत्नं नमेशान्यस्य सहगुणनाम्यस्य श्रीनिवासनाम्यस्य पूर्णिमानाम्यस्य राहुलनाम्यस्य सहगुणं बलिचन्द्रगोत्रस्य वेङ्कटेश्वर लक्ष्मीनाम्यस्य वेङ्कटसायिचन्द्रनं सहगुणं मराठगोत्रस्य विजयकुमारनाम्यस्य नागलक्ष्मीनाम्यस्य सन्तोषकुमारनाम्यस्य अनुषानाम्यस्य सान्वीनाम्यस्य श्रेयानाम्यस्य साईकरणां राजेश्वरनं सहगुणं गुण्डगोत्रस्य नागराजनाम्यस्य कृष्णनाम्यस्य विनीतानाम्यस्य अक्षतनं भ्रमराम्बनं सहगुणं क्रीडाजलगोत्रस्य श्रीनिवासनं जनलक्ष्मीनाम्यस्य आदित्यनाम्यस्य पार्थसारथनं सहगुणं श्रीचक्रव कौण्डन्यगोत्रस्य सुनीलनाम्यस्य श्रीकरणं धीरनं संजयनं सहगुणं वेङ्कटेश्वरस्य विजयगोपालनाम्यस्य लक्ष्मीकुमार शरचन्द्रनाम्यस्य लास्यनाम्यस्य सिद्धान्तचन्द्रनं धर्मकुमारं सुतीक्ष्णचौर्यगोत्रस्य नागभूषणनागभूषणस्य रविनाम्यस्य वीरेन्द्रं समर्शनं अक्षत्रं मनीषं मध्याह्नं मयाशं सहगुणं विभगोत्रस्य कुमारबाबनाम्यस्य प्रशान्तनाम्यस्य यजुर्वेदकुमारनाम्यस्य वेङ्कटरमणनाम्यस्य आनन्दमानाम्यस्य धर्मकुमारं संगमगोत्रस्य मधुसूदननाम्यस्य पद्मावतीनाम्यस्य हरिप्रसादनाम्यस्य मन्दिरनाम्यस्य रत्नानाम्यस्य चन्द्रप्रकाशनाम्यस्य ज्योत्स्नाप्रियानाम्यस्य देवीशनाम्यस्य सहकुटुम्बानां मैडिपालगोत्रस्य अमरेन्द्रनं लिङ्गारायण महपतिनाम्यस्य विजयभास्करन् मरिप्राणं तन्वीरेड्डां मल्वीरेड्डाम्यस्य सहकुटुम्बानां यनिजलगोत्रस्य किरणकुमारनाम्यस्य माधवीनाम्यस्य चिन्मयादित्यानाम्यस्य लिङ्गमनाम्यस्य सुभद्रनाम्यस्य सहकुटुम्बानां बाग्दालगोत्रस्य लिङ्गमनाम्यस्य लावण्यनाम्यस्य रञ्जनानाम्यस्य मणिहासनं सहकुटुम्बं चण्डीश्वरगोत्रस्य विवेकानन्दनाम्यस्य लीलावतनाम्यस्य विक्रान्तनाम्यस्य पद्मिनीनाम्यस्य मनस्विनाम्यस्य हर्षिनं सहकुटुम्बानां वीणोलगोत्रस्य माधवेन सहकुटुम्बं दराडगोत्रस्य शेखरं सरळतं तीक्ष्णं सहकुटुम्बानां कपिलमहर्षिगोत्रस्य राजेश्वरनाम्यस्य पुष्पनाम्यस्य अभिषेकनश्रुतिप्रियाणं सहकुटुम्बं मातृशगोत्रस्य वेङ्कटगोपालकृष्णमूर्तिनाम्यस्य सत्यबालसुन्दरनाम्यस्य वेङ्कटसूर्य अच्युतरामसुब्बरनाम्यस्य लीलाहरिप्रियानाम्यस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य श्रीनिवासनाम्यस्य मालतीनाम्यस्य लक्ष्मीकान्तं सहकुटुम्बानां पशुनेलगोत्रस्य साईनाथनाम्यस्य माधवनं सहकुटुम्बं कलानिगोत्रस्य धर्मेन्द्रनं शोभानाम्यस्य हरिशन्द्रनं राधिकानं सहकुटुम्बानां वैडिपालगोत्रस्य वरसाई कृष्णनाम्यस्य वेङ्कटरमणनाम्यस्य दुर्गालक्ष्मीनाम्यस्य मणिकण्ठनाम्यस्य नागलक्ष्मणं सहकुटुम्बं भार्गवशूद्रस्य वंशीकृष्णनाम्यस्य ललितानाम्यस्य वंशीकृष्णनाम्यस्य ललितानाम्यस्य सहकुटुम्बानां शास्त्रपतिगोत्रस्य पट्टाभि रामनाम्यस्य बालसरस्वतीनाम्यस्य रविकुमारनाम्यस्य लक्ष्मणं आदित्यनाम्नं सहकुटुम्बं जयचन्द्रगोत्रस्य रसयनाम्नं ललितान्तं वरुणकुमारं धरानन्तं मन्दनानं सहकुटुम्बं अच्युतगोत्रस्य सुब्रह्मण्यनाम्यस्य पल्लवीनाम्यस्य नव्यश्रीनाम्यस्य साईशरणं सहकुटुम्बं विनायकगोत्रस्य श्रीनिवासं दिव्यानन्तं वरुणेनं सहकुटुम्बानां चण्डेश्वरगोत्रस्य अशोकनाम्यस्य राहुल राकेश दामन निर्माण दिवाकर मणिवेणु मधुरेश्वरगोत्रस्य रमेश कुमार शिवानंद गांधीनं सहकुटुम्बं हिमतलगोत्रस्य कृष्णयनाम्यस्य निर्माण शिवानंद सहकुटुम्बं माधुरेश्वरगोत्रस्य आदित्य निहारिकानं सहकुटुम्बं जयगौडगोत्रस्य श्रीधररेड्डिनाम्यस्य प्रसन्नलक्ष्मणाम्यस्य सन्तोषनाम्यस्य जयशेतन सहकुटुम्बं सुब्रतगोत्रस्य महेन्द्र यादवनाम्यस्य कुमारनाम्यस्य स्नेहानं साईशरणं मनुष्टं मल्लिकार्जुनं पद्मानं सहकुटुम्बं कौशिकगोत्रस्य अलोककुमारनाम्यस्य वेङ्कटकुमारनाम्यस्य हिमानीनाम्यस्य प्रियाञ्जनं सहकुटुम्बं त्रिवत्सगोत्रस्य हरेकुमारनाम्यस्य विशानाम्यस्य महातीनं सन्दीपनं सहकुटुम्बं जनार्दनगोत्रस्य बालायनाम्यस्य जनाबाबुनाम्यस्य आनन्दनाम्यस्य सौजन्यनाम्यस्य धनश्रीलक्ष्मणाम्यस्य नवमिका श्रीलक्ष्मणं सहकुटुम्बं वेदरसगोत्रस्य
रामकृष्ण चैतन्य श्रीलक्ष्मण अन्नपूर्ण दहगुणमानं अरेकवरमत्रस्य वेङ्कटस्वामिनाम्निस्य रत्नावतिनाम्निस्य नित्यश्रीनाम्निस्य आदित्यन संयमणि लिङ्गप्पनं दहगुणम् अन्तुश्वत्रस्य रतनाम्निस्य राजेश्वरं दहगुणम् अक्षिन्दवर्गस्य नरसिंहनाम्निस्य स्वप्नानाम्निस्य लक्ष्मीकान्तनाम्निस्य हेमन्तनाम्निस्य लक्ष्मीनाम्निस्य दायशरदनं दहगुणं जनार्दनवर्गस्य बालयन इन्द्रियकल्पत्रस्य वेङ्कटेशं श्रीदेवनन्तं मन्दिरनं दहगुणं दिनेशकल्पत्रस्य राघवेश्वरनाम्निस्य रमादेवीनाम्निस्य रविकृष्णनाम्निस्य प्रियादेवीनाम्निस्य धन्वीनागसायिशनं दहगुणं सुमृतकल्पत्रस्य विनुमादनाम्निस्य मुन्निचन्द्रनाम्निस्य नित्यसायिशनाम्निस्य नेत्रसायिशनं दहगुणं नाम्निस्वत्रस्य श्रीनिवासनाम्निस्य मन्दिरानाम्निस्य साईकृष्णनाम्निस्य अखिलान् सहगुणमानं कश्यपऋषिवर्गस्य निखिलं अनुचरं दहगुणं बालबलवर्गस्य महेन्द्रनाम्निस्य गीतानाम्निस्य ऋषिकिरणं दहगुणं चन्द्रोज्वर्गस्य रविनाम्निस्य राधिकानाम्निस्य अविनाशनाम्निस्य वीरस्वामिनाम्निस्य लक्ष्मीनं दहगुणं शिवभद्रस्य शङ्करराजनाम्निस्य जलधनं ओङ्कारनं शिवाननं दहगुणं मणिकलवर्गस्य वेङ्कटनारायणाम्निस्य यतिसावित्रीनाम्निस्य यतिराज श्रीनिवासनाम्निस्य पूर्णनं दहगुणं बैरिबालवर्गस्य कोडावीरवेङ्कटसत्यनारायणाम्निस्य श्रीलक्ष्मीनाम्निस्य साईदुर्गाप्रसादनाम्निस्य वेङ्कटतेजनं दहगुणं नागेश्वरवर्गस्य श्रीनिवासनाम्निस्य स्वातिराणीनाम्निस्य ऋषिकनं मर्षिकनं दहगुणं सत्यकरणेश्वरस्य भवन्तिकाशान्त नागरिकानाम्निस्य योगांशवाणीनाम्निस्य पाण्डवनाम्निस्य आद्यम्मानं दहगुणमानं अक्षरवर्गस्य भिक्षवदनाम्निस्य अद्यम्मानाम्निस्य श्यामकुमारनाम्निस्य साईकुमारनं स्वातिनं दहगुणमानं गार्गीगोत्रस्य श्रीनिवासनाम्निस्य वसन्तनाम्निस्य विहितनाम्निस्य नितिनसायनं दहगुणं गणाब्रह्मोत्रस्य शैलोनाम्निस्य लक्ष्मीनाम्निस्य हेमन्तप्रसादनाम्निस्य नन्दिनं साईगिरिधरनं संगीतानं दहगुणं गौणिनिवर्गस्य पारिजातनाम्निस्य वेङ्कटेशनाम्निस्य मन्दिरानाम्निस्य लक्ष्मीप्रसन्नानं दहगुणमानं भैरवा वसुबलवर्गस्य स्वप्नानाम्निस्य नागचन्द्रनाम्निस्य नितिनं दहगुणमानं गौणिनिवर्गस्य वेङ्कटकृष्णमणिनाम्निस्य रञ्जनी विजयकृष्णकुमारनाम्निस्य विष्णुतेजकार्तिकं दहगुणं गौणिनिवर्गस्य प्रदीपनाम्निस्य पद्मावतीनाम्निस्य वासन्तीनाम्निस्य बालमहेशं दहगुणं नीलमहाश्वरस्य विनोदमणितनं दहगुणं मुकुनिरवर्गस्य राजेन्द्रनाम्निस्य अर्चनानाम्निस्य महेश्वरनाम्निस्य ओङ्कारनं दहगुणमानं श्री भगवताग्नेय भगवतीचरण सायन्तन्यान्द्रे देवी कोसमदेवता पूजान्तकल्ये ओं सर्वमंगलमांगल्ये शिवे सर्वार्थके शरण्ये त्र्यंबके देवी नारायण नमस्ते भीमाभ्यमं ध्यायामि धनुर्भुजम् आवाहयामि सिंहासनं अक्षतान् समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आसनं समर्पयामि शुद्धाधिकस्नानं महाभोष्टां स्नानं समर्पयामि वस्त्रार्थं पुष्पं समर्पयामि यज्ञोपवीतार्थं अलङ्करणार्थं पुष्पं समर्पयामि नानाविध परिमलपत्रपुष्पपूजां करिष्ये ॐ जातवेदस्य नवमसोमराति यदोन्दहादि वेदः परिजदुर्गा निविस्वान् आदिवसन्दं दयदास्यग्ने अग्निवर्णान्तवदाय अन्तिमं परिवर्तनं कर्मपदेशदुर्गां दुर्गां देवदेवं प्रणमहं प्रपद्ये अतरसिद्धरसे नमः अज्ञेयं पारयामं यो अस्मान् स्वस्ति दुर्गा निविस्वाः ओषधद्वीपा मूलान उभे मा धोकायतन यायतयोः विश्वानि नो दुर्गः जातवेदस्यन्दं नहव वेदादिवैषे अग्ने अत्रिवन्मनसा गणान् अस्माकं भूतविदा नूनां दुर्गणानि लघुन्धामाननुक्रमज्ञिगुम् उभयं परमान्तस्थातु तानाः परिषद् दुर्गा निविस्वाक्षाः देव हरिदर्गात्यग्निः प्रश्नाशिकमेभ्यो धरिषुगणाश्च भूत नव्यसदस्ये स्वाञ्चाग्नि नमो विद्या स्वास्मभ्यन्दसोपगमाय विश्वा भोजरदुष्टमं योजितचन्द्रवेद विष्णु अनिरञ्जयमनाकस्य कृष्णमहितं वदामि वैष्णवीं लोक ध्यानादिनन्तां गात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ॐ शान्तिः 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 देवाख्यमः नानाविध परिमलपत्रपुष्पपूजां समर्पयामि धूपम् साक्षात् देवस्य नैवेद्यं ओम आजमनेन दामोदरं मट्टिदनप्रियामि कर्पूर नीराजनं समर्पयामि नमो
महेश्वरो वै समोजाते कुबेराय वै सोनाय महाराजाय नमः ओम तद्ब्रह्मा ओम तद्वायुः ओम तदात्मा ओम तत्सत्यम् ओम तत्सर्वम् ओम तत्तु ओम तत्पुरोगमः ओम तत्सर्वभूतेषु गुहायां विष्णुदिषु ओम मेघना समयस्कारस्वं रुद्रस्वं विष्णुत्वं ब्रह्मत्वं प्रजापतिपन्तावः भोज्य वीरसमृतं ब्रह्मभोर्गोऽसुरं विधानसरविज्ञानं विष्णुसहस्रनाम ब्रह्माधिपति ब्रह्मणोधिपति ब्रह्माश्वमे अर्थ सदा शिवं वेदोपवर्णन्दित्य मन्त्रपुष्पनिवर्तयामि प्रदक्षिण नमस्कार साष्टांग नमस्कार अपराध नमस्कार पूजां समर्पयामि